व्याख्या मुद्रां करशरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकाः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्य महाभाष्यव्याख्याने। पूर्वदिने तत्र विचारः अभवत् यत् पठिष्यति हि आचार्यः भुवादिपाठः प्रातिपदिकाणवयत्यानिवृत्त्यर्थः। यावता पठिष्यति पचादयश्च क्रियाः भवति क्रियाः कर्तृ भवन्तीति अस्त्वयं कर्तृसाधना भवतीति भावः। किं वक्तव्यमेतत् नहि कथम् अनुच्यमानं गम्यते एतेन अभीतं सूत्रेण भुवादिधातवः इति कथं नेदम् आदिग्रहणं वदे औणादिकः इय कर्तृसाधना भुवं वदन्ति इति वादयति। अत्र कश्चन विचारः करणीयः भवति। अत्र भाष्यकारः प्रतिपादयति यत् भुवादिपाठः अतः वर्तते प्रातिपदिकाणवयति इत्यादि निवृत्त्यर्थः। एतस्य किं तात्पर्यं? यत्र प्रातिपदिकः एव धातुः भवति सनाद्यन्ता धातवः इति सूत्रेण धातुसंज्ञायां जातायां तदा तस्य अनेन धातुसंज्ञा न भवेत्। यदा तत्र आणवम् आचष्टे इति आणवयति अत्र एवं रूपेण अत्र आणव शब्दात् णिचि कृते आणवयति इति रूपं भवति। अत्र आणव इति शब्दः प्रातिपदिकः, आणव इति प्रातिपदिकः, तेन तस्य आणवति इति रूपं भवति। चेत् पाठः न स्वीक्रियते तर्हि आणव इत्यस्य आणवति इत्यस्यापि तत्र क्रियावाचकत्वात् एतस्यापि धातुसंज्ञा अनेनैव सूत्रेण स्यात् इत्यर्थः। स न भवेत् इति कृत्वा तत्र भुवादिपाठः अत्र विशेष्यते। यतोहि अत्र अग्रे कथयति भाष्यकारः पठिष्यति हि यत् पचादयश्च क्रियाः भवति क्रियायाः कर्त्रो भवन्ति। तो अत्र अत्र भवन्ति इति अस्त्यां कर्तृसाधना भवति इति भावः। अत्र भाव शब्दः इति भाववचनः धातुः इति अयं पक्षः यदा स्वीक्रियते तदा अत्र भवति इति भावः कर्तृसाधना अर्थात् कर्तरि अत्र तत्र प्रत्ययः गृहीतव्यः। कर्तरि तु घय न भवति अथवा अत्र बाहुल्कात् तथापि कर्तुं शक्यते तदा भावः इत्यर्थः। अत्र प्रश्नः भवति किम् एतादृशः पाठः स्वीकरणीयो वा भवति इति भावः। किं वक्तव्यमेतत्? भाष्यकारः कथयति नहीं। तर्हि यदा न वक्तव्यं भवति तर्हि अनुच्यमानं
अनुच्यमानस्य ज्ञानं कथं स्यात्, कथम् अनुच्यमानं गमिष्यति। अत्र भाष्यकारः कथयति एतेनैव अभिहितं सूत्रेण, अर्थात एतेनैव सूत्रेण अभिहितं भवति। एतत्सूत्रमेव सर्वं बोधयति। कथम् एतत्सूत्रं बोधयति? भुवादेव धातवः इति एतस्यापि विचारं सम्यक् विदधाति भाष्यकारः। नेदम आदिग्रहण, अर्थात तत्र भुवादि इत्यत्र आदि शब्दस्य ग्रहणं नास्ति। तर्हि कस्य ग्रहणं वर्तते? यदि आदि शब्दः न स्यात् तर्हि भुवादयः धातवः इति सूत्रस्य स्वरूपमेव कथं सिद्ध्यति? भाष्यकारः कथयति अत्र वादि इति शब्दः वर्तते। भू इति शब्दः, वादि इति शब्दः। कथं वादी इति शब्दः वर्तते? भूपूर्वक वदधातोः अत्र औणादिकः इञ प्रत्ययः अतुब्धादि सूत्रेण वृद्धिर्भवति, तेन वादि इति भवति। स्वरूपं किं वर्तते तस्य? भुवं वदन्ति इति भुवादयः इति तत्र विग्रहः भविष्यति। अत्र इञ प्रत्ययः तादृशः करणपदात् धातोः यस्य विधानं भवति सः पाणिनिसूत्रे तत् विधायकं पाणिनिसूत्रं किमपि नास्ति, अपि तु औणादिकं सूत्रं वर्तते। अत एव भाष्यकारः कथयति वदे अयम् औणादिकः इञ प्रत्ययः कस्मिन् अर्थे भवति? कर्तृसाधना, कर्तरि अर्थे भवति। भुव बन्धन्ति इति भुवादयः। एतस्य सम्यक् विचारं कैयटः नागश्च कुर्वतः। पूर्वं पठिष्यति हि आचार्य इति विषये कैयटः कथयति पठितानाम् एव भाववचनानां धातुसंज्ञा नान्येषां। येषां भुवादिगणे पाठः वर्तते तेषामेव धातुसंज्ञा भवति पाठस्य तत्र स्वीकारात्। ये क्रियावाचकाः सन्ति किन्तु भुवादिगणे तेषां पाठः नास्ति। एवं भूताः नाम धातवः अणाडवयति वट्टयति प्रभृतयः तेषां धातुसंज्ञा भवति। अतः पठितानामेव भाववचनानां, भाववचनानां भाववाचकानां क्रियावाचकानां धातुसंज्ञा नान्येषाम्। अत्र यदुक्तं वर्तते यत् अस्त्वयम्, अस्त्वयम् भवन्तीति, अस्त्वयं कर्तृसाधना भवतीति भावः। एतस्मिन् विषये कथयति अत्र भवतीति भूः इति कर्तरि क्विप् प्रत्ययः न तु कर्मणि। भवतीति भूः तत्र कर्तरि क्विप् प्रत्ययः वर्तते। अर्थस्तु अभिन्न एव, अर्थः स एव भवति। यो हि भवति स एव भाव्यते, नान्यः। या भवति स एव भाव्यते, अन्यः कश्चन नास्ति। अथवास्मात् हेतोः अत्र अर्थभेदः न भवति। अत्र नेदमिति, अर्थात् अत्र नेदम् आदिग्रहणम् इत्यस्य किं तात्पर्यम्? भाष्यकारः इत्थं कथं प्रतिपादितवान्? वस्तुतः तत्र भाष्यकारेण कथितम् अत्र वकारः मङ्गलार्थकः। पूर्वं यदा प्रश्नः अभवत् अत्र वकारः
इत्यस्य किं प्रयोजनं? भुवादीनां वकारोऽयं मङ्गलार्थः कुतोऽयं वकारः इति पूर्वं प्रश्नः सञ्जातः। ये तावत् संहितया निर्देशः क्रियते भुवादय इति भवितव्यम्, अथ संहिता भू आदयः इति भवितव्यम् इति प्रश्ने सति तत्र वार्तिककारः कथितवान् भुवादीनां वकारोऽयं मङ्गलार्थः प्रयुज्यते। तस्य तथा व्याख्यानं पूर्वं विहितमासीत्। अधुना भाष्यकारः तस्य विषये कथयति। सर्वत्र मङ्गलाचरणं न भवति। यत्र मङ्गलाचरणं शास्त्रद्वारा विहितं वर्तते तत्रैव मङ्गलाचरणं विधीयते। वह शास्त्रद्वारा विहितं वर्तते मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रथन्ते इति उक्तं। मङ्गलादीनि अर्थात ग्रन्थस्य आदौ मङ्गलाचरणं, मध्ये मङ्गलाचरणं, अन्ते च मङ्गलाचरणम्। आदौ मङ्गलाचरणं वृद्धिरादि सूत्रे तत्र कृतं वर्तते। एतत् सूत्रं यद् वर्तते भुवादौ धातवः न चादौ न च मध्ये न चान्ते, तर्हि अत्र वकारो मङ्गलार्थः इति कथनमेव उचितं नास्ति। यद्यपि भाष्यकारः तत्रापि तथा प्रतिपादितवान्, किन्तु कश्चन चेत् कस्यचित् वाक्यविशेषस्य अर्थं विदधाति सः अर्थः तस्यापि अभिमतो भवति इति तत्र कश्चन एवं भूतः तत्र सिद्धान्तः नास्ति। यदा पृथक्तया स्वकीयं विचारं प्रस्तौति तदैव तस्य तत् अभिमतं भवति। फलतः यद्यपि वकारोऽयं मङ्गलार्थः इति रूपेण यत् उक्तं वर्तते वार्तिके तस्य विचारोऽपि भाष्यकारः तत्र कथितवान्। अत्र भाष्यकारः एव कथयति तथा भिन्नरूपेण तथा व्याख्याति। अतएव कैयटः कथयति नेदमिति। नेदम् आदिग्रहणं। यदा आदिग्रहणं क्रियते तदा भू वा इत्यत्र वकारोऽयं मङ्गलार्थः इति विषये तत्र प्रश्नः भवितुमर्हति। अत्र आदिशब्द एव नास्ति। भू इति शब्दः केवलं वर्तते भवनं भूः, यथा कर्तृसाधनः भू इति शब्दः उक्तं वर्तते। भवति इति भावः, भवन्ति इति अस्त्ययं कर्तृसाधनः भवति इति भावः एवं तत्र उक्तवान्। अत्र वृद्धि शब्दस्य मङ्गलार्थं प्रयुक्तत्वात् वकारः मङ्गलार्थः न उपयुज्यते इति कैयटः व्याख्याति। तो भू इति शब्दस्य कः अर्थः? तो भू इत्यत्र भवनं भू अर्थात भू उत्पत्तिमान इत्यर्थः। न तो भू इति सत्ता, सत्तार्थः नास्ति तत्र, अपितु यतो हि सत्तार्थोऽपि वर्तते भू धातोः, उत्पत्तिरपि वर्तते। उत्पत्तिरपि वर्तते, सत्तापि वर्तते। तो अत्र भवनं भूः इत्यत्र उत्पत्तिरूपम् अर्थम् आदायैव क्युप्रत्ययः। तेन भुवं जायमानम् अर्थं ये अभिदधति ते धातवः। भुवं जायमानम् उत्पद्यमानम् अर्थं ये अभिदधति अभिदधति कथयति कथयन्ति ते धातवः। एवं रूपेण अत्र वर्तते। अतएव यदा सत्तार्थकः भूधातुः स्यात् तर्हि भवत् अत्र भवति यस्य जायमानम् अर्थम् अभिदधाति इति अर्थः कथं स्यात्? अतएव अत्र कैयटः कथयति भवतिरत्र जन्मवाची गृह्यते न तु सत्तावाची। यतो हि
सिद्धार्थाभिधायिनां संज्ञा न भवति। यस्य अर्थस्य कथनं पूर्वमेव विद्यते तस्य पुनः संज्ञाकरणं न विद्यते, अपूर्वस्यैव संज्ञाकरणं भवति। अतएव यः उत्पन्नः भवति तस्य अभिधायकं किमपि तत्र पदं नास्ति, तत्र तथा संज्ञावाचकस्य पदस्य परिकल्पना तत्र क्रियते। अत्र धातु इति संज्ञा क्रियते। कस्य स्यात्? जायमानस्य अर्थस्य अभिधायकाः ये सन्ति तेषां धातु संज्ञा बोधनाय एतत् सूत्रं भवति। भवतिरत्र जन्मवाची गृह्यते न तु सत्तावाची, सिद्धार्थाभिधायिनां संज्ञा न भवति इति तात्पर्यम्। अत्र कैयटः सम्यक्तया एतस्य भाष्यग्रन्थस्य आय। यद्यपि नागेशकथने किमपि नूतनता नास्ति, कैयटग्रन्थमेव स व्याख्यातवान्। अर्थस्तु अभिन्न एव। एतस्मिन् विषये स्वकीयं वक्तव्यं प्रस्तौति नागेशः। एवं च कर्तृसाधन कर्म साधनयोः अविशेषः, अर्थात कर्तरि चेत प्रत्ययः क्रियते सोऽपि तस्य तथैव अर्थः, कर्म साधनेऽपि तथैव अर्थः। कथं समं वर्तते अविशेषः? फले दोषवारणमपि समं, फले दोषवारणमपि तुल्यं वर्तते। तर्हि उभयोः स्थाने कस्मिन् अर्थे प्रत्ययः करणीयः कि प्रत्ययः? तदुच्यते न्यायप्राप्तश्च कर्तृसाधनः इति स एव अस्तु। यद्यपि कर्तृसाधन विधाने कर्म साधन विधाने उभयत्र तत्र अर्थभेदः नास्ति, अविशेषः। फले दोषवारणमपि तुल्यं वर्तते, किन्तु प्रथमोपस्थितस्य अनिराकरणात् कर्तृसाधनाय गृह्यते। एवं रूपेण एतस्य व्याख्यानं नागेशेन अत्र प्रतिपादितम्। अत्र प्रश्नः भवति, वदेह अयम् औणादिकः इय कर्तृसाधनः, एतस्य किं तात्पर्यम्? उणादिगणेऽपि एतादृशं किमपि सूत्रं नास्ति यत् एवं भेदम् इय प्रत्ययं तेन सूत्रेण भवेत्। तर्हि कथम् अत्र भाष्यकृता उक्तम्? अत्र वदेह अयम् औणादिकः इय कर्तृसाधनः पूर्वं वदन्ति इति भूवादयः। एतस्य तात्पर्यमाह नागेशः बाहुलकादिति भावः। उणादेव बहुलम् इत्यत्र बहुलशब्दस्य कथनं वर्तते, अतः बाहुलकात् अत्र इय प्रत्ययः भवति इत्यर्थः। अत्र कैयटः यत् व्याख्यातवान् वृद्धिशब्दस्य मङ्गलार्थस्य प्रयुक्तत्वात् बकारो मङ्गलार्थः नोपयुज्यते इत्यत्र नागेशभट्टस्य कः विचारः? नागेशभट्टः कथयति, मध्यमङ्गलस्य शिवशमरिष्टस्य इत्यादिभिरेव सिद्धत्वेन इदं नातीव उपयुज्यते इति भावः। तत्र यथा आदौ वर्तते वृद्धिरादैचित् सूत्रम्, तत्र मङ्गलार्थं वृद्धिशब्दः प्रयुक्तो वर्तते। तथैव मध्ये किं सूत्रं तत्र अभिमतं वर्तते? यस्य ग्रहणम् अत्र वर्तते। एतस्मिन् विषये
अत्र नागेशभट्टः प्रतिपादयति यत् अत्र चतुर्थाध्यायस्य चतुर्थपादस्य यत् सूत्रं वर्तते किंच तत् शिवशमरिष्टस्य करे इति सूत्रम्। तदेव सूत्रं मध्यमंगलाचरणं वर्तते। यतो हि पंचमाध्यायस्य पूर्वम् एतत् सूत्रं वर्तते। चतुर्थाध्यायस्य च तत्र उपान्तं सूत्रम्। यतो हि अन्तिमं सूत्रं वर्तते भावे च तस्य समीपवर्ती तस्मात् पूर्वम् उपदिष्टं वर्तते शिव समरिष्टस्य करे। अत्र शिव शब्दः स्वयं मंगलकारकः वर्तते इति कृत्वा एतत् सम्यक् प्रतिपादयति नागेशभट्टः यत् मध्यमंगलस्य शिव समरिष्टस्य इत्यादिभिरेव सिद्धत्वेन अत्रत्यं वकारं मंगलार्थ इति कथनं यद् वकारः मंगलार्थ इति कथनं वर्तते कात्यायनस्य तत् उचितं नास्ति। यद्यपि सोऽपि पूर्वपक्षरूपः एव कथञ्चित् एतदपि समाधानं भवितुमर्हति इति रीत्या तथा तस्य विषये वक्तुं शक्यते। तो अत्र एवम् अत्र जायमानस्य इत्यस्य किं तात्पर्यम् यत् अत्र उक्तं वर्तते यत्र भुवम् इत्यत्र जायमानम् अर्थं ये अभिदधति ते धातवः। अत्र जायमान इत्यस्य किं तो जायमानम् इत्यत्र जायमानत्वेन प्रतीयमानम् इत्यर्थः। जायमानत्वेन प्रतीयमानम् इत्यस्य तात्पर्यम्। इत्थम् अत्र विचारः सञ्जातः। अधुना कश्चन विचारः भवति भाववचनो धातु इति भवतः एकः पक्षः सो पश्चात् प्रयुक्तः वर्तते। प्रथमः पक्षः क्रियावचनो धातु अस्ति। भवति विद्यतीनां क्रियावचनो धातुः इति पक्षे धातु संज्ञा नैव भवितुमर्हति इति कृत्वा अयं पक्षः स्वीकृतः भाववचनो धातुः। किंतु भाववचने धातौ तदर्थ प्रत्यय प्रतिषेधः इति वार्तिककारः आक्षिपति। यदा भाववचनः धातुः इति पक्षः स्वीक्रियते तदा भावार्थकः यः प्रत्ययः तत्र विहितः वर्तते तस्यापि धातु संज्ञा स्यात्। भाष्यकारः कथयति भाववचने धातौ तदर्थस्य प्रत्ययस्य प्रतिषेधो वक्तव्यः। भाववचनः धातुः यदा अयं पक्षः वर्तते तदा तदर्थस्य भावार्थकस्य प्रत्ययस्य यत्र विधानं वर्तते तस्य धातु संज्ञा न भवेत् इति कृत्वा तत्र तादृशः प्रतिषेधः कश्चन करणीयः यत् भाववचनानां प्रत्ययानां धातु संज्ञा न भवति। प्रत्ययानां धातु संज्ञा न भवति। एवं रूपेण तत्र क्व दोषः। भाष्यकारः उदाहरणं प्रस्तौति। शिष्ये शिं इति धातु शयनार्थे वर्तते। तो शयनार्थत्वात् अयं धातुः आक्रमकः भवति। फलतः अत्र यदा भावे तत्र लिट् लकारः क्रियते तस्यावस्थायां लिट् इत्यस्य स्थाने ता प्रत्ययः प्रथमपुरुषैकवचने लिटस्तथैरेश्रेच इति सूत्रेण तत्र तकारस्थाने एष आदेशः शी ए इत्यवस्थायां लिट् इति सूत्रेण तत्र द्वित्वे अभ्यास आदिकार्ये सति शी शी ए इत्यवस्थायां यणि सति शिष्ये इति रूपं निष्पद्यते। अत्र शिष्ये इत्यत्र यः प्रत्ययः अत्र ए इति वर्तते सः भावार्थकः। भाववचनः धातुः इति रीत्या
अयं प्रत्ययोपि भाववचनः वर्तते, अतः एतस्यापि धातुसंज्ञस्य बहु सुन्दरं। प्रश्नः भवति भवतु नाम धातुसंज्ञा का हानि, कस्य दोषः स्यात् धातुसंज्ञायां जातायाम् इति प्रश्नः। एतस्मिन् विषये तत्र उच्यते अशीतित्यात्वं प्रसज्येत आदेश उपदेशे शिति इति सूत्रेण अत्र आत्वं प्रसज्येत। शिष्या इति स्यात्, शिष्ये इति न भवेत्। यतोहि अत्र यह प्रत्ययः आदेश विधायक नहीं आदेश विधायकं यत् सूत्रं वर्तते तद् धातोः विधानं करोति। उपदेशे धातोः यः एष तस्य आत्वं भवति। तत्र उपदेशे वर्तते धातुसूत्र गुणोणादि वाक्यलिङ्गानुशासन विधिरीत्या अत्र प्रत्ययस्य प्रत्ययत्वात् अत्र उपदेशोऽपि वर्तते। अथ च तत्र धातु विहितोः अपि वर्तते। फलतः अत्र उपदेशे धातु संबन्धित्वात् अत्र एतस्मात् अत्र एतस्य तत्र आत्वं स्यादेव। तद्धि धातोर्विहितं, तद्धि नाम आत्वम्, आत्वस्य विधानं तत्र धातोरेव भवति। यतोहि आदेश उपदेशे शिति सूत्रे धातोः इत्यस्य सम्बन्धः भवति इत्यर्थः। यद्यपि धातोः इत्यत्र तादृशः सम्बन्धः नास्ति, तथापि एवं वक्तव्यम्। एतस्य व्याख्यानं शिष्ये इत्यस्य व्याख्यानं करोति कैयटः भावार्थाभिधायित्वात् प्रत्ययस्य धातु संज्ञा प्रसंगात्वात् आत्वं प्राप्नोति। यतोहि अत्र भावे लकारः वर्तते, भावार्थाभिधायित्वं तस्य प्रत्ययस्य विद्यते एव इति कृत्वा धातु संज्ञा एतस्य भवति। धातु संज्ञायां जातायाम् आदेश उपदेशेति सूत्रेण अत्र आत्वं भविष्यति। अथ च अनिमित्तिकं वर्तते। अयम् आत्वम् अनिमित्तिकं वर्तते। अशिति इत्यत्र यद् वर्तते शिति परे न भवति। अशित् इत्यत्र पर्युदाशः नास्ति, अपितु प्रसज्य प्रतिषेधः वर्तते। एवं नास्ति अशिति शिति भिन्ने प्रत्यये परे एवं न भवति तस्य अर्थः, अपितु शिति परे तु न भवति, शित् परे अत्र न भवति इत्येव तस्य तात्पर्यं वर्तते। अतः अनिमित्तिकोऽयं तद्धि अनिमित्तिकम्। अनिमित्तिकः शीति तु प्रतिषिध्यते, शीति परे तस्य प्रतिषेधः भवति। एकारोच्चारणं तु यदा कर्तृकर्मणो लकारस्तदर्थम्। अत्र एकारोच्चारणं किमर्थं वर्तते? यदा कर्तरि लकारः कर्मणि लकारः तदर्थं वर्तते। अत्र तु भावे लकारः। फलतः तत्र एकारस्य किमपि तत्र फलं नास्ति। पाठस्तु न तावत् अस्य मनसि वर्तते। अस्य नाम प्रश्नकर्तुः चेत् वादिगणपठितत्वं वादिगणपठितत्वे सति भाववाचकत्वं धातुत्वम् इति यत् स्यात् तर्हि शिष्ये इत्यत्र दोषः न स्यात्। किन्तु यः प्रश्नकर्ता स इत्थं मन्यते यत् पाठ विषये तत्र चिन्तनं नास्ति इत्यर्थः। अतएव पाठस्तु तावत् अस्य मनसि न वर्तते, अस्य प्रश्नकर्तुः आक्षेपकर्तुः मनसि न वर्तते इत्यर्थः। तदा अयं दोषः। अत्र यत् नागेशभट्टः न एवं तत्र प्रदीपकारः व्याख्यातवान् तस्य विषये तद्धि धातोरिति इत्यस्य तात्पर्यं वर्तते यत् आदेच इत्यात्वं स्यात् इति कथनं यस्य वर्तते स इत्थं मन्यते यत् आदेश उपदेशे शिति इति सूत्रे धातोः सम्बन्धः वर्तते इत्यस्य सम्बन्धः वर्तते। अतएव
नागेशः प्रतिपादयति आदेच इत्यत्र धातु इति संबध्यते इति वार्तिक कृता अभिमानः इति भाव इति कथ्यते। भाष्यकारस्तु उपदेश ग्रहण बलेनैव तत्र धातुः इत्यस्य असंबन्धं वक्ष्यते। भाष्यकारस्य तस्मिन् सूत्र विषये किं तात्पर्यं वर्तते? उपदेश ग्रहण बलेनैव तत्र सर्वं भवेत्। धातु इत्यस्य तत्र संबंध विधानस्य तत्र आवश्यकता एव नास्ति। अत्र तु नात्वं शिति न इति निषेधेन शित् प्रत्यय परत्व योग्य एव एजन्ते आत्मप्रवृत्ति। वस्तुतः अत्र आत्मं न भवति, भवितुमर्हति। कथं? यतोहि सूत्रं शिति न इति कथयति। तो शिति न भवति इत्यस्य किं तात्पर्यम्? शित् परत्व योग्यत्व रूपं यत्र स्वरूपं वर्तते एजन्तस्य तस्यैव आत्मं भवति। यत्र शित् परत्व योग्यता नास्ति तत्र न भवति। शिष्ये इत्यत्र यः एकारः तत्र शित् परत्व योग्यता नास्ति, तस्यैव प्रत्ययत्वात्। प्रत्ययात् प्रत्ययस्य विधानं न भवति इत्यर्थः। प्रकृतेः प्रत्ययस्य विधानं भवति, प्रत्ययात् प्रत्ययस्य विधानं न भवति इति दृश्यते। इति दृश्यते। अयं नियमः वर्तते। अत्र तु नात्वं शिति न इति निषेधेन शित् प्रत्यय परत्व योग्ये एव एजन्त आत्मप्रवृत्ते एजन्ते आत्मप्रतिबोध्यम् यम विधिं प्रति न्यायेन एकारोच्चारण सामर्थ्य आत्मं न स्यात्। अतएव एकारोच्चारण इति रूपेण अत्र शोभनं व्याख्यानं नागेशभट्टस्य सुकृतं वर्तते। अधुना अग्रे सरामः। अत्र वार्तिककारः कथयति यदि एतरेतराश्रयं च प्रत्यये भाववचनं तस्माच्च प्रत्ययः। भवान् कथयति अत्र शिष्ये इत्यादिषु स्थलेषु अत्र धातुत्वापत्तिः स्यात् तेन आदेश उद्देश्य इति सूत्रेण अत्र आत्मोपसर्ज्यते। अत्र भाववचनः धातुः इति चेत् पक्षः स्वीक्रियते। अत्र इतरेतराश्रयत्वमपि स्यात्। इतरेतराश्रयं भवति। का इतरेतराश्रयता? प्रत्यये भाववचनत्वं तस्माच्च प्रत्ययः। अर्थात उत्पन्ने ही प्रत्यये भाववचनत्वं गम्यते स तावत् भाववचनात् उत्पाद्यः तदितरेतराश्रयं भवति। इतरेतराणि च कार्याणि न प्रकल्पन्ते इति भाष्यपङ्क्तिः। किं तात्पर्यम् एतस्याः पङ्क्तेः? तावदुच्यते। इतरेतराश्रयं नाम अन्योन्याश्रयः। अन्योन्याश्रयः कथं भवति? अत्र लकारस्य विधानं यदा भावे अर्थे भवति तदनन्तरमेव तस्य स्थाने लकारस्य स्थाने तत्र त प्रत्ययः भवति, स च भावार्थकः भवति। उत्पन्ने ही प्रत्यये भाववचनत्वं गम्यते। तो यावत् प्रत्ययः नोत्पाद्यते तावत् भाववचनत्वं न गम्यते। स च तावत् भाववचनात् उत्पाद्यः। और प्रत्ययोऽपि भाववचनादेव भवति इति कृत्वा सति भाववचनत्वे प्रत्ययः, प्रत्यये सति भाववचनत्वं। तो पूर्वं प्रत्ययः स्यात्। यदा प्रत्ययः भवति तदा भाववचनत्वं गम्यते। यदा भाववचनत्वं गम्यते तदा प्रत्ययः। एवं भूतः अत्र अन्योन्याश्रयः भवति। अतएव भाष्यकारः कहते प्रत्यये भाववचनत्वम् अर्थात प्रत्यये विधाने सति भाववचनत्वस्य ज्ञानं भवति। भाववचनाच्च प्रत्ययः यदा भाववाची भवति तदा तस्मात् प्रत्ययः उत्पद्यते। उत्पन्ने ही प्रत्यये भाववचनत्वं गम्यते स च तावत् भाववचनात् उत्पाद्यः स च तावत् प्रत्ययः।
भाववचनात् उत्पाद्यते। एवं इतरेतराश्रयता भवति। बहुधुनाम इतरेतराश्रयता कहानि उच्यते। इतरेतरस्राणि स्वकार्याणि न प्रकल्पन्ते। तात्पर्यम् तत्र अन्योन्याश्रय दोषग्रस्तं यत् शास्त्रं तत् शास्त्रस्य वाक्यार्थबोधाभावात् तच्च शास्त्रं स्वकीयं विधान यत् तत् विधेयं वर्तस्य विधानं न कर्तुमर्हति इति तात्पर्यम्। एतस्य व्याख्यानं किञ्चित् वदति प्रदीपकारः। प्राक् शास्त्र व्यापारात् समुदायः एव नास्ति। शास्त्र व्यापारात् प्राक्, व्यापारात् नाम व्यवहारात्, शास्त्र व्यवहारात् पूर्वं तत्र समुदायः एव शिष्येति समुदाय एव न भवति। कुतो अन्वय व्यतिरेकाभ्याम् अर्थस्य प्रविभागः। तस्मिंश्च असति भाववचन परिज्ञानात् धातुत्व न व्यवतिष्ठते। अर्थात यदा तत्र तथा व्यवस्था न भवति तर्हि भाववचन परिज्ञानं न भवति। भाव तत्र असति अर्थात तस्मिन् तादृशे अर्थे तत्र तादृश समुदायस्य अभावात् असति तस्मिन् समुदाये भाववचन अपरिज्ञानात् भाववचनस्य विज्ञानं न भवति। यदा भाववचनस्य ज्ञानं न स्यात् तर्हि धातुत्वम् अपि न स्यात्। धातुत्वाभावात् प्रातिपदिक संज्ञा न स्यात्। एवं रीत्या अत्र धातु संज्ञा एतत् समुदायस्य न भवितुमर्हति। इतरेतराश्रयस्य तादृशस्य दोषसत्वात् इति विचारः वर्तते प्रदीपकारस्य। भाष्यकारः तत्र समादधाति द्वितीयस्य आक्षेपस्य विषये। सिद्धं तु नित्यशब्दत्वात् अनाश्रित्य भाववचनत्वं प्रत्ययः। वैयाकरणनये सर्वे शब्दाः नित्याः भवन्ति। अतएव सिद्धं तु नित्यशब्दत्वात्, शब्दाः नित्याः इति सिद्धान्तः। तर्हि यदा शब्दः नित्यः तो शिष्ये इति प्रयोगोऽपि नित्यः वर्तते। तो तत्र अनाश्रित्य भाववचनत्वं प्रत्ययः। तत्र शीङ् इत्यस्य भाववचनम् अनाश्रित्यैव अत्र त लकारः त प्रत्ययश्च भवति। तेन शिष्ये इति रूपं निष्पद्यते। अतः तत्र दोषः नास्ति। तत्र आत्वापत्तिः भवितुमर्हति। सिद्धमेतत् कथं नित्यशब्दत्वात्। नित्याः शब्दाः नित्येषु शब्देषु अनाश्रित्य भाववचनत्वं प्रत्ययः उत्पद्यते एव रूपेण भाष्यस्य समाधानं वर्तते। एतत् सिद्धमेव अर्थात् अनुनाश्रय दोषः अत्र न भवितुमर्हति। भवतः कथनं वर्तते। पूर्वं भाववचनं तदनन्तरं प्रत्ययः, प्रत्ययात् तत्र भाववचनता सिद्ध्यति। एवं रूपेण अनुनाश्रय दोषः कश्चन आगतः। अत्र उच्यते नित्यशब्दत्वात्। तत्र शब्दाः नित्याः। शब्दाः नित्याः नित्येषु शब्देषु अनाश्रित्य भाववचनं। भाववचनं भाववाचकत्वम् एतस्य शब्दस्य अविचार्यैव अत्र प्रत्ययस्य विधानं भवति। तेन अत्र प्रत्ययः तथा आयाति। प्रत्ययस्य तथा सत्वात् अत्र आत्वापत्तिः आदेशो श्रीसूत्रेण आपतति। तद्वारणाय अत्र भाववचनः धातु इति पक्षः न स्वीकरणीयः इति पक्षः अत्र प्रथमः पक्षः तत्र दृढः भवति। अत्र कैयटः किञ्चित् एतस्य सम्यक् व्याख्यानं विदधाति। तच्च विचारणीयमपि वर्तते। व्यवस्थिता एव पचत्यादयः समुदायाः संश्रेष्ठार्थाभिधायनः केवलम् उत्प्रेक्ष प्रक्रियाम् अर्थविभागः शब्दविभागस्य च उपोध्रियते इत्यर्थः। तात्पर्यं पचति, पठति, लिखति एतानि पदानि व्याकरणादिशास्त्रेण तेषां साधनं नैव क्रियते। तर्हि किं क्रियते? तेषां तत्र केवलं स्मरणं क्रियते। प्रक्रिया स्मरणं कृते। अतएव एतत् व्याकरणशास्त्रं
स्मृतिशास्त्रं कथ्यते। तस्याः साधुत्व प्रक्रियायाः केवलं स्मरणं क्रियते चेत् तेषां तत्र प्रयोगाणां सिद्धिः व्याकरणशास्त्रं कुर्यात् तर्हि एते सर्वेपि शब्दाः अनित्याः स्युः, नित्याः शब्दाः। अतएव भाष्य तत्र कैयटः तस्य व्याख्यानं ददाति, व्यवस्थिता ये पचत्यादयः समुदायाः, व्यवस्थिताः अनादिकालतः एव तादृशाः प्रयुक्ताः दृश्यन्ते। अदेव सृष्टिरपि अनादि। प्रायः अयं विवादः वर्तते केषुचित् विद्वत्सु, यत्र पूर्वं भाषा अनन्तरं जगत्, अथवा पूर्वं जगत् अनन्तरं भाषा। वस्तुतः यः सिद्धान्तः वर्तते सृष्ट्या सहैव भाषायाः प्रादुर्भावः। सर्वाणि अपि शास्त्राणि, सर्वाणि अपि तत्र सर्वमपि साहित्यं, वैदिकसाहित्यं यद् वर्तते मुख्यतः यत् सृष्टि प्रक्रियापि वेदैनैव सिद्ध्यते। वेदमादाय एव, अतएव भगवान् श्रीमन्नारायणः ब्रह्मणे पूर्वं वेदमेव प्रयच्छति, अनन्तरं ब्रह्मा वेदप्रभावेण सृष्टिप्रक्रियां विदधाति। अतएव सर्वत्र उक्तं वर्तते वेदैरेव सर्वेपि शब्दाः तेषां संज्ञाविधानं यत्किञ्चित् वर्तते तस्य परिज्ञानं तत्र वर्तते। अतएव यस्य निश्वसितं वेदाः इत्यपि शास्त्रे लिखितं वर्तते। भगवतः श्रीमन्नारायणस्य श्वासभूताः इमे वेदाः सन्ति। अतएव अनादयः वेदाः कथ्यन्ते, तेषाम् आदिर्नास्ति। ब्रह्मस्वरूपत्वात् वेदो वै ब्रह्म इत्यपि तत्र प्रतिपादितं वर्तते तत्र ब्राह्मणग्रन्थेषु। एवं रीत्या अत्र शब्दाः नित्याः इति आश्रीयते वैयाकरणे। तत्र अतएव कैयटः प्रतिपादयति, व्यवस्थिता ये पचत्यादयः समुदाय संश्रेष्टार्थाभिधायिनः केवलम् उत्प्रेक्ष प्रक्रियायाम् अर्थ विभागः शब्द विभागश्च उपोद्ध्रियते, उपोद्धारः भवति। तस्य कथं तत्र प्रक्रिया विभागः वर्तते, कथम् अर्थ विभागः वर्तते, कथं प्रक्रियायाम् अर्थ विभागः शब्द विभागश्च वर्तते, प्रकृतेः किं स्वरूपं, प्रत्ययस्य किं स्वरूपम्, एतत् सर्वं तत्र केवलम् उपाध्रियते, केवलं तादृशः विचारः क्रियते। अतएव स विचारोऽपि काल्पनिकः। व्याकरणशास्त्रमपि प्रयुक्तस्य वाक्यस्य तत्र तादृशं तत्र परिकल्पनं विदधाति। शब्दानां तत्र पच धातुमादाय अथवा प्रातिपदिकमादाय तत्तत् प्रत्यय विधानं यद्वर्तते तत् स्मरणमेव। शब्दाः तु लोके शास्त्रे च तथैव प्रसिद्धाः सन्ति, तेषां निर्माणं तत्र न भवति। अतएव भाष्यकारः अपि प्रतिपादयति, यः कश्चन घटार्थी कुम्भकारकुले गत्वा घटं कुरु कार्यं करिष्यामि, तथैव कश्चन शब्दप्रयोगार्थी वैयाकरणकुलं गत्वा न कथयति शब्दं कुरु प्रयोग क्षे इति। अनेन शब्दानां नित्यता स्वयमेव सिद्ध्यति इति भाष्यकारस्य आशयः। अतएव यदा अनाश्रित्य भाववचनं प्रत्ययः इत्यस्य तात्पर्यं कैयटः ददाति, पारमार्थिकं नाश्रीयते परिकल्पितं तु आश्रीयते एव। अर्थात शब्द साधुत्व प्रक्रिया स्मरण समये तत्र पारमार्थिकस्य आश्रयणं न भवति, प्रयोगकाले पारमार्थिकं भवति। पारमार्थिकं नाश्रीयते परिकल्पितं तु आश्रीयते। परिकल्पितस्य तत्र प्रकृति प्रत्ययस्य परिकल्पना एव भवति। तो परिकल्पनम् अत्र आश्रीयते। तत्ततः हि शब्दान्तराणि अर्थान्तरेषु प्रयुज्यन्ते। तत्ततः परमार्थता, परमार्थता सर्वेपि शब्दाः तत्तदर्थविषये स्वयं प्रयुक्ताः भवन्ति। तस्य कृते व्याकरणशास्त्रं न किमपि करोति, किन्तु प्रक्रियावस्थायां
तत्र अर्थ विभागः शब्द विभागः एतस्य उपाधारं विदधाति उपध्रियते इत्यस्य तात्पर्यम्। अत्र कैयटस्य यत् कथनं वर्तते समुदायाः संसृष्टार्थाभिधायिनः इत्यस्य किं तात्पर्यम्? एतस्य तात्पर्यं वदति नागेशः संसृष्टोपस्थापकः अर्थात् तादृश संसर्ग विशिष्टस्य उपस्थापकः भवति। प्रकृति प्रत्यययोः कः सम्बन्धः? तादृशं सम्बन्धं परिज्ञापयितुमेव शास्त्रप्रयोगः वर्तते। अतः संसृष्टोपस्थापकः इति तस्य तात्पर्यम्। इत्थम् एतादृशः विचारः भवति। अग्रे तत्र पुनः विचारः क्रियते कात्यायनेन। प्रथम भावग्रहणं च प्रथमं भावग्रहणं च कर्तव्यं प्रथमं यो भावम् आह इति। कुतः पुनः प्राथम्यं? किं शब्दतः औषित अर्थतः किंचातः यदि शब्दतः सनादीनां धातुसंज्ञा न प्राप्नोति पुत्रीयति वस्त्रीयति अथ अर्थतः सिद्धा सनादीनां धातुसंज्ञा सएव तु दोषः भाववचने तदर्थ प्रत्यय प्रतिषेधः। एवं तर्हि नापि शब्दतः नापि अर्थतः किं तर्हि अभिधानतः सुमध्यमे विधाने यः प्रथमं भावम् आह तस्य ग्रहणं भवति। प्रथम भावग्रहणं च। किं तात्पर्यम् एतस्य? यः आक्षेपः सञ्जातः यत् भाववचने धातौ तदर्थ प्रत्यय प्रतिषेधः। चेत् भाववचनः धातु इत्युच्यते तर्हि भावार्थकः यः प्रत्ययः तस्यापि धातुसंज्ञा स्यात् इति दोषः उत्थापितः। तस्य विषये यः आक्षेपः आगतः तस्यापि समाधानं भगवता भाष्यकारेण कैयटेन तत्र वार्तिककारेण च कृतं। सिद्धं तु नित्यशब्दतः अनाश्रित्य भाववचनत्वं प्रत्ययः। फलतः प्रथम आक्षेपस्य समाधानं नैव सञ्जातम्। अतः प्रथम भावग्रहणं च अनेन तत्समाधानम् उच्यते कात्यायनेन भाष्यकारेण। किं समाधानं? प्रथम भावग्रहणं च कर्तव्यम्। यस्मिन् शब्दे प्रथमं भावग्रहणं भवति तं भावम् आश्रित्यैव धातुसंज्ञा जायते। शिष्ये इत्यत्र किमस्ति? शीङ् इति धातु तस्य प्रथमः भावः या शयन रूपः तम आदाय तस्य धातु संज्ञा पूर्वं संजाता। अनुना तस्मात् यः प्रत्ययः विहितः तदर्थः द्वितीयः भावः प्रत्ययार्थत्वेन सह भावः उच्यते। अतः प्रथम भावपदवाच्यता तत्र प्रत्ययार्थे नास्ति इति कृत्वा नैव सः गृह्यते। फलतः अत्र धातुसंज्ञा तस्य प्रत्ययस्य भाववचनत्वेपि न भवितुमर्हति। अतः न कश्चन दोषः इति विचारः। अतः प्रथम भावग्रहणं च कर्तव्यं प्रथमं यो भावम् आह इति। तो शिष्येति प्रथमं भावं कः? शीङ् इत्याह तस्यैव धातुसंज्ञा भवितुमर्हति। द्वितीय भावबोधकं किमस्ति? कः अस्ति? प्रत्ययः। तस्य धातुसंज्ञा न भवितुमर्हति। अत्र प्रश्नः भवति प्रथमं भावम् आह इत्यस्य किं तात्पर्यम्? यतोहि अत्र विकल्पद्वयं भवति। कुतः पुनः प्राथम्यं? किं शब्दतः औषित अर्थतः? प्राथम्यं शब्दतः ग्राह्यम् अर्थतो वा ग्राह्यम् इति प्रश्नः भवति। अर्थदृष्ट्या यस्य प्राथम्यं भवति तस्य ग्रहणं करणीयं वा? शब्दतः यस्य प्राथम्यं तस्य ग्रहणं करणीयं वा? एतस्मिन् विषये तत्र यद्यपि विकल्पद्वयं स्थापितं तथापि विकल्पद्वय विषयेपि भाष्यकारः ज्ञानार्थम् अत्र कथयति किंचातः भवतु न
शब्दतो वा प्राथम्यं भवेत्, अर्थतो वा प्राथम्यं भवेत्, कः अत्र नूतन विचारः भवति? उच्यते यदि शब्दतः सनादीनां धातुसंज्ञा न प्राप्नोति, शब्दतः प्राथम्यं चेदुच्यते तर्हि सनादीनां धातुसंज्ञा न प्राप्नोति। कथं? यदा अत्र धातोरेव सनादयः प्रत्ययः भवितुमुच्यति, तत्र बुभूषति इति भवति, कर्तुमिच्छति चिकीर्षति। पूर्वं क्री धातु तेन भावः उच्यते शब्दतः, प्राथम्यं कस्य वर्तते? भूधातोः क्री धातोः सन सनिसति, तत्र सन इत्यनेन यः भावः इच्छारूपः दृश्यते सः द्वितीया भावः, परतः सन्नन्तस्य प्रातिपदिक धातुसंज्ञैव न स्यात्। सनादीनां धातुसंज्ञा न प्राप्नोति। एवं पुत्रीयति वस्त्रीयति इत्यत्रापि न प्राप्नोति चेत् अर्थतः उच्यते धातुसंज्ञा सनादीनां धातुसंज्ञा न प्राप्नोति। पुत्रीयति वस्त्रीयति इत्यत्रापि तथैव। अत्र क्यच् प्रत्ययः अर्थतः चेदुच्यते, अथ अर्थतः सिद्धा सनादीनां धातुसंज्ञा, तत्र अर्थतः तत्र अस्त्येव इति तत्र सिद्धा भवति। स एव तु दोषः न, एवं तत्र सिद्धा सनादीनां धातुसंज्ञा स एव तु दोषः। तत्र भाववचने तदर्थ प्रत्यय प्रतिषेधः यः सः दोषः अत्र आयात्येव, यतो हि सन इति प्रत्ययः, तस्मात् तेन यः प्रत्ययः तेन यः भावपदार्थः प्रतीयते स तु अस्त्येव। अत्र सः दोषः भाववचने प्रतिषेधः अत्र प्राप्यते, सः दोषः, तस्य वारणाय कश्चन यत्नः करणीयः। एवं तर्हि नापि शब्दतः नापि अर्थतः, शब्दतः अपि तथा न कल्प्यते, अर्थतः अपि न तत् कल्प्यते। किं तर्हि किं करणीयम्? अभिधानतः, अभिधानेन यस्य वर्तते। अभिधानतः इत्यस्य किं तात्पर्यम्? अन्येन अनभिहितं भावं यः आह सः धातुः, तस्य एतस्वरूपं भवति। यः एवं वर्तते येन केनापि तस्य कथनं, तस्य भावस्य कथनं केनापि कृतं न भवेत्, तदर्थम् अत्र उच्यते सुमध्यमे विधाने यः प्रथमं भवेत्। सुमध्यम अत्र गृह्यते, अभिधाने यः प्रथमम् आह भावं तस्य ग्रहणो भवति। एवं रीत्या अत्र कैयटस्य एतस्मिन् विषये नागेशभट्टस्य च भूयान् विचारः वर्तते। सः विचारः अनन्तरम् अस्माभिः विचारितः स्यात्, यतो हि समयः तादृशः नास्ति तस्य विचारस्य, तस्य अल्पीयत्वात्। फलतः अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।